सूर्यस्पर्धिकिरीटम् ऊर्ध्वतिलकप्रोद्भासिफालान्तरं कारुण्याकुलनेत्रम् आर्द्रहसितोल्लासं सुनासापुटं गण्डोद्यन्मकराभकुण्डलयुगं कण्ठोज्ज्वलत्कौस्तुभं त्वद्रूपं वनमाल्यहारपटल श्रीवत्सदीप्रं भजे। केयूराङ्गद कङ्कणोत्तम महारत्नाङ्गुलीयाङ्कित श्रीमद्बाहुचतुष्कसङ्गतगदा शङ्खारिपङ्केरुहा काञ्चित् काञ्चन काञ्चिलाञ्छित लसत्पीताम्बरालम्बिनी आलम्बे विमलाम्बुजद्युतिपदां मूर्तिं तवार्तिच्छिदं यत्रैलोक्यमहीयसोऽपि महितं सम्मोहनं मोहनात् कान्तं कान्तिनिधानतोऽपि मधुरं माधुर्यधुर्यादपि सौन्दर्योत्तरतोऽपि सुन्दरतरं त्वद्रूपमाश्चर्यतोऽपि आश्चर्यं भुवने न कस्य कुतुकं पुष्णाति विष्णो विभो। तत्तादृङ्मधुरात्मकं तव वपुः सम्प्राप्य सम्पन्मयी सा देवी परमोत्सुका चिरतरं नास्ते स्वभक्तेष्वपि तेनास्या बत कष्टम् अच्युत विभो त्वद्रूपमानोज्ञक प्रेमस्थैर्यमयात् अचापलबलात् चापल्यवार्तोदभूत्। लक्ष्मीस्तावकरामणीयक हृतैवेयं परेष्वस्थिरा इत्यस्मिन्नन्यदपि प्रमाणमधुना वक्ष्यामि लक्ष्मीपते। ये त्वध्यानगुणानुकीर्तन रसासक्ता हि भक्ता जनाः तेष्वेषा वसति स्थिरैव दयितप्रस्तावदत्तादरा।